नमो नमः। दशमकक्ष्यायाः मणिका इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं पञ्चमपाठस्य प्रथमं भागं पठामः। पाठस्य नाम अस्ति अभ्यासवशगं मनः इति। अत्र पाठस्य आरम्भे एव एकः संवादः दत्तः अस्ति। वयं तं संवादं शृणुमः। आदौ संगीता वदति। अमूल्यः एषः पुस्तकानां सङ्ग्रहः। सङ्गीते अयम् अस्माकं विद्यालयस्य पुस्तकालयः। अहो, अत्र तु ग्रन्थचक्रिका अपि अस्ति। आम्, अस्यां ग्रन्थचक्रिकायाम् अनेके संस्कृतग्रन्थाः स्थापिताः। वेदाः, उपनिषदः, रामायणं, महाभारतं, पुराणानि। कथमत्र गीता तु न दृश्यते? अयि, गीता तु महाभारतस्य एव अंशः। महाभारते तु कौरवपाण्डवानां युद्धं वर्णितम्। मुग्धे, किं न जानासि? तस्मिन् एव युद्धकाले श्रीकृष्णः मोहग्रस्तम् अर्जुनं यत् उपादिशत् तदेव गीतायां निबद्धम्। आम्, स्मरामि। परं कस्तावत् उपदेशः? तस्य उपदेशस्यैव एकम् अंशम् अद्य वयं पठामः किल। शीर्षकस्तु अभ्यासवशगं मनः। कोऽर्थः अस्य शीर्षकस्य? मनः चञ्चलं, परम् अभ्यासेन वशं गच्छति। आदौ शीर्षकस्य अर्थं पश्यामः। अभ्यासवशगं मनः। अत्र पदद्वयम् अस्ति। प्रथमम् अभ्यासवशगं, द्वितीयं मनः। अभ्यासवशगम्, अभ्यासेन वशं गच्छति इति अस्य विग्रहः अस्ति। अर्थात् निरन्तरं प्रयासेन मनः अधीनं भवति। अभ्यासेन इत्यत्र अभ्यास इति अकारान्त पुंलिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। अर्थात् नित्यनिरन्तरप्रयासेन इत्यर्थः। वशम् इत्यत्र वश इति अकारान्त पुंलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। अर्थात् अधीनं, नियन्त्रणे इत्यर्थः। गच्छति इत्यत्र गम् धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। अर्थात् याति अथवा भवति। मनः इत्यत्र मनस् इति सकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् अन्तःकरणं, ज्ञानकर्मेन्द्रियम् इत्यर्थः। अर्थात् वारं वारं निरन्तरम् अभ्यासेन एव मनसः उपरि नियन्त्रणं भवति। अधुना भावम् अवगच्छामः। गच्छति अर्थात् याति, भवति। वशं गच्छति अनेन कः अभिप्रायः? वशं गच्छति अनेन अभिप्रायः अस्ति अधीने भवति। किं वशे अर्थात् अधीने भवति? मनः अधीने भवति। केन अथवा कथं मनः अधीने भवति? अभ्यासेन, निरन्तरं प्रयासेन मनः अधीने भवति। अभ्यासवशगं मनः इति शीर्षकस्य भावः कः अस्ति? अभ्यासवशगं मनः इति शीर्षकस्य भावः अस्ति निरन्तरं प्रयासेन मनः अधीने भवति। अभ्यासवशगं मनः वारं वारं निरन्तरम् अभ्यासेन एव मनसः उपरि नियन्त्रणं भवति। अधुना पाठेऽस्मिन् प्रदत्तानां श्लोकानां गानं कुर्मः। सावधानेन शृण्वन्तु। पञ्चमः पाठः। अभ्यासवशगं मनः। अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। श्रीकृष्णः उवाच काम एष क्रोध एष
रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणम् शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः ध्यायतः विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम्। अर्जुन उवाच चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। श्रीकृष्णः उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। सम्प्रति श्लोकानां विवरणं कुर्मः। आदौ प्रथमं श्लोकं पश्यन्तु। अर्जुनः उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। इदानीं प्रथमश्लोकस्य पदच्छेदं कुर्मः। अर्जुनः उवाच अथ केन प्रयुक्तः अयं पापं चरति पूरुषः अनिच्छन् अपि वार्ष्णेय बलात् इव नियोजितः इति। अस्य श्लोकस्य अन्वयं पश्यामः। वार्ष्णेय अथ केन प्रयुक्तः अयं पूरुषः अनिच्छन् अपि बलात् नियोजितः इव पापं चरति इति। भावार्थः अर्जुनः श्रीकृष्णं प्रति पृच्छति यत् हे वृष्णिकुले उत्पन्न श्रीकृष्णप्रभो अयम् आत्मा केन प्रेरितः भवति यत् इच्छां विना अपि बलपूर्वकं पापकार्ये संलिप्तः भवति एवं च पापकार्यम् आचरति। इदानीं श्लोकस्य आङ्ग्लार्थं पश्यामः। Arjuna said, O descendant of Vrishnikula, by which is one impelled to sinful acts, even unwillingly, as if engaged by force. अधुना श्लोकस्य शब्दार्थान् पश्यन्तु। अर्जुनः इत्यत्र अर्जुन इति अकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् कुन्तेः द्वितीयः पुत्रः इत्यर्थः। उवाच इत्यत्र वच् धातुः लिट् लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् अवदत् इत्यर्थः। वार्ष्णेय इत्यत्र वार्ष्णेय इति अकारान्त पुंलिङ्गशब्दः सम्बोधने एकवचनम् अस्ति, अर्थात् वृष्णिकुले उत्पन्न हे कृष्ण इत्यर्थः। केन इत्यत्र किम् इति मकारान्त सर्वनाम पुंलिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् केन माध्यमेन इत्यर्थः। प्रयुक्तः इत्यत्र प्र उपसर्गः युज् धातुः क्त प्रत्ययः प्रयुक्त इति अकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् नियुक्तः इत्यर्थः। अयम् इत्यत्र इदम् इति मकारान्त सर्वनाम पुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् एषः इत्यर्थः। पूरुषः इत्यत्र पूरुष इति अकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् जीवः इत्यर्थः। पूरुषः
इति आर्षप्रयोगः अस्ति। गीतावेदोपनिषदादिषु प्रयुक्तः अयं शब्दः आर्षप्रयोगः भवति। अनिच्छन् न इच्छन् इत्यत्र इष् धातुः शत्रिप्रत्ययः पुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् इच्छां विना इत्यर्थः। बलात् इत्यत्र बल इति अकारान्तनपुंसकलिङ्गशब्दस्य पञ्चमी विभक्तिः एकवचनम् अस्ति, अर्थात् बलपूर्वकम् इत्यर्थः। नियोजितः इत्यत्र नि उपसर्गः युज् धातुः णिचि क्त प्रत्ययः पुंलिङ्गं प्रथमा विभक्तिः एकवचनं च वर्तते, अर्थात् नियुक्तः अथवा प्रेरितः इत्यर्थः भवति। पापम् इत्यत्र पाप इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् अकार्यम् अकृत्यं वा इत्यर्थः। चरति इत्यत्र चर इति धातुः लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् आचरणं करोति इत्यर्थः। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। चरति अर्थात् आचरति, करोति। कः करोति? मनुष्यः करोति। मनुष्यः किं करोति? मनुष्यः पापं करोति। किं मनुष्यः स्वेच्छया पापं करोति? न, मनुष्यः स्वेच्छया पापं न करोति। तर्हि मनुष्यः कथं पापं करोति? मनुष्यः बलपूर्वकम् अर्थात् स्व इच्छां विना पापं करोति। किम् अयं मनुष्यः केनापि प्रेरितः भूत्वा पापं करोति? आम्, अयं मनुष्यः केनापि प्रेरितः भूत्वा पापं करोति। अत्र वार्ष्णेय इति पदं कस्य कृते प्रयुक्तम्? अत्र वार्ष्णेय इति पदं श्रीकृष्णस्य कृते प्रयुक्तम्। वार्ष्णेय अथ पापं चरति इति वाक्यं कः कं प्रतिवदति? वार्ष्णेय अथ पापं चरति इति वाक्यम् अर्जुनः श्रीकृष्णं प्रतिवदति। अधुना द्वितीयं श्लोकं पश्यन्तु। श्रीकृष्णः उवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विध्येनमिह वैरिणम्। अधुना अस्य श्लोकस्य पदच्छेदं पश्यन्तु। कामः एषः, क्रोधः एषः, रजोगुणसमुद्भवः, महाशनः महापाप्मा विद्धि एनम् इह वैरिणम् इति अस्य पदच्छेदः भवति। साम्प्रतम् अस्य श्लोकस्य अन्वयं पश्यामः। रजोगुणसमुद्भवः एषः, कामः एषः, क्रोधः, महाशनाः महापाप्मा एनम् इह वैरिणं विद्धि इति भवति। भावार्थः, हे अर्जुन, अस्मिन् लोके कामः, क्रोधः, लोभः, मोहः एते चत्वारः दुर्गुणाः सन्ति। रजोगुणात् उत्पन्नः अयं कामः क्रोधस्य कारणम् अस्ति। अयं बहुभोगम् इच्छति, पापी च अस्ति। अतः त्वम् एनं कामं वैरिणम् अर्थात् शत्रुं जानीहि। इदानीं श्लोकस्य आङ्ग्लार्थं पश्यामः। Sri Krishna said, lust and anger are born out of deep passion, meaning Rajoguna. They are all devouring and prompt sinful deeds. They need to be understood as enemies in this world. इदानीम् अस्य श्लोकस्य शब्दार्थान् पश्यामः। श्रीकृष्णः इत्यत्र श्रीकृष्ण इति अकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् श्रीकृष्णः इत्यर्थः। उवाच इत्यत्र वच् धातुः लिट् लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् उक्तवान् इत्यर्थः।
रजोगुणसमुद्भवः इत्यत्र रजोगुणसमुद्भव इति अकारान्तपुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् रजोगुणात् समुद्भवः यस्य सः इति विग्रहः भवति। रजोगुणात् इत्यत्र रजोगुण इति अकारान्तपुंलिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति, अर्थात् चञ्चलगुणात् इत्यर्थः। समुद्भवः इत्यत्र सम् एवं उद् उपसर्गः भूधातुः अच् प्रत्ययः वर्तते। समुद्भव इति अकारान्तपुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् उत्पन्नः इत्यर्थः। रजोगुणात् समुद्भवः यस्य सः रजोगुणसमुद्भवः। महाशनः इत्यत्र महाशन इति अकारान्तपुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् बहुभोजी इत्यर्थः। महत् अशनं यस्य सः इति विग्रहः। महत् इत्यत्र महत् इति तकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् अत्यधिकम्। अशनम् इत्यत्र अशन इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् भोजनम्। महापाप्मा इत्यत्र महापाप्मन् इति नकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम्, अर्थात् महापापी अथवा महान् अपराधी इत्यर्थः। महान् पाप्मा यस्य सः महापाप्मा इति अस्य विग्रहः। पाप्मा इत्यत्र पाप्मन् इति नकारान्तपुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम्, अर्थात् पापम् अथवा अपराधः इत्यर्थः। एनम् इत्यत्र एतद् इति दकारान्तसर्वनामपुंलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् कामम्। इह इति अव्ययपदम् अस्ति, अर्थात् अस्मिन् संसारे इति अर्थं बोधयति। वैरिणम् इत्यत्र वैरिन् इति नकारान्तपुंलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् शत्रुम्। विद्धि इत्यत्र विद् धातुः लोट् लकारः मध्यमपुरुषः एकवचनम् अस्ति। जानीहि ज्ञानं कुरु इत्यर्थः। अधुना भावम् अवगच्छामः। समुद्भवति अर्थात् उत्पन्नः भवति। कः उत्पन्नः भवति? कामः एवं क्रोधः उत्पन्नः भवति। कामः एवं क्रोधः कस्मात् उत्पन्नः भवति? कामः एवं क्रोधः रजोगुणात् उत्पन्नः भवति। अर्जुनः कम् अवगच्छेत्? अर्जुनः कामं क्रोधं च अवगच्छेत्। अर्जुनः कामं क्रोधं च केन रूपेण अवगच्छेत्? अर्जुनः कामं क्रोधं च शत्रुरूपेण अवगच्छेत्। अर्जुनः कामं क्रोधं च शत्रुरूपेण कुत्र अवगच्छेत्? अर्जुनः कामं क्रोधं च शत्रुरूपेण इह संसारे अवगच्छेत्। अर्जुनः कामं क्रोधं च शत्रुरूपेण इह संसारे कथम् अवगच्छेत्? यतो हि कामः एवं क्रोधः महाशनः अर्थात् महाभोजी, महापाप्मा अर्थात् महापापी अस्ति। अतः अर्जुनः एनं शत्रुरूपेण अवगच्छेत्। अधुना तृतीयं श्लोकं पश्यामः। शक्नोति हेव यः सोढुं प्राक् शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः। अधुना अस्य श्लोकस्य पदच्छेदं कुर्मः। शक्नोति इह एव यः सोढुं प्राक् शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः सः सुखी नरः। अधुना श्लोकस्य अन्वयं पश्यन्तु। यः शरीरविमोक्षणात् प्राक्
कामक्रोधोद्भवं वेगम् इह एव सोढुं शक्नोति सः नरः युक्तः सः सुखी भवति। अधुना भावार्थम् अवगच्छामः। यः मानवः शरीरस्य त्यागात् अर्थात् मरणात् पूर्वं कामक्रोधात् उत्पन्नम् ईर्ष्यारागद्वेषसदृशं विकारम् अस्मिन् एव लोके सोढुं समर्थः अस्ति सः एव मानवः योगी सुखी च भवति। अधुना आङ्ग्लार्थं पश्यामः। Before giving up the present body, if one is able to control the senses and impulses arising out of lust and anger, then he is a yogi, happy and satisfied man. इदानीम् अस्य श्लोकस्य शब्दार्थान् पश्यामः। यः इत्यत्र यद् इति दकारान्त सर्वनाम पुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् यः कः अपि नरः अथवा मानवः इत्यर्थः। शरीरविमोक्षणात् इत्यत्र शरीरविमोक्षण इति अकारान्त नपुंसकलिङ्गशब्दः पंचमी विभक्तिः एकवचनम् अस्ति, अर्थात् शरीरस्य त्यागात्। प्राक् इति अव्ययपदं पूर्वम् इत्यर्थं बोधयति। कामक्रोधोद्भवम् इत्यत्र कामक्रोधोद्भव इति अकारान्त पुंलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् कामात् क्रोधात् च उत्पन्नम् इत्यर्थः। वेगम् इत्यत्र वेग इति अकारान्त पुंलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् विकारम्। इह इति अव्ययपदम् अस्ति, अर्थात् अस्मिन् संसारे। एव इति अव्ययपदं निश्चयार्थकम् अस्ति, अर्थात् निश्चयेन। सोढुम् इत्यत्र सः धातुः तुमुन् प्रत्ययः अस्ति, एतत् अव्ययपदम् अस्ति, अर्थात् सहनाय शक्नोति। इत्यत्र शक् धातुः लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् समर्थः अस्ति। सः इत्यत्र तद् इति दकारान्त सर्वनाम पुंलिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् नरः अथवा मनुष्यः। युक्तः इत्यत्र युज् धातुः क्त प्रत्ययः पुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् योगी अथवा साधकः। सुखी इत्यत्र सुखिन् इति नकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् आनन्दितः अथवा प्रसन्नः। सुखम् अस्य अस्ति इति सुखी, अर्थात् यस्य पार्श्वे सुखं भवति सः नरः सुखी कथ्यते। अधुना भावावबोधनं पश्यामः। सुखी भवति अर्थात् सुखम् अनुभवति। कः योगी एवं सुखी भवति? मानवः योगी एवं सुखी भवति। कीदृशः मानवः योगी एवं सुखी भवति? यः वेगम् अर्थात् विकारं सोढुं समर्थः भवति सः मानवः योगी एवं सुखी भवति। कीदृशं विकारं सोढुं समर्थः मानवः योगी एवं सुखी भवति? कामात् क्रोधात् उत्पन्नं विकारं सोढुं समर्थः मानवः योगी एवं सुखी भवति। कामक्रोधोद्भवम् इति पदस्य अर्थः कः अस्ति? कामक्रोधोद्भवम् इति पदस्य अर्थः कामात् क्रोधात् च उत्पन्नम् इति अस्ति। कदा कामात् क्रोधात् च उत्पन्नं वेगं सोढुं समर्थः मानवः योगी एवं सुखी भवति? शरीरविमोक्षणात् प्राक् एव कामक्रोधोद्भवं वेगं सोढुं समर्थः मानवः योगी एवं सुखी भवति। अर्थात् यः मनुष्यः शरीरविमोक्षणात् प्राक् कामक्रोधोद्भवं वेगम् इह
अर्थात अस्मिन् एव संसारे सोढुं शक्नोति सः नरः युक्तः सः सुखी भवति। अधुना चतुर्थं श्लोकं पश्यन्तु। ध्यायतः विषयान् पुंसः संगस्तेषुपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते। आदौ श्लोकस्य पदच्छेदं कुर्मः। ध्यायतः विषयान् पुंसः संगः तेषु उपजायते संगात् संजायते कामः कामात् क्रोधः अभिजायते। इदानीं श्लोकस्य अन्वयं कुर्मः। विषयान् ध्यायतः पुंसः अर्थात् मानवस्य तेषु अर्थात् विषयेषु संगः उपजायते संगात् कामः संजायते कामात् क्रोधः अभिजायते। इदानीं श्लोकस्य भावार्थं पश्यामः। यः पुरुषः सर्वदा सांसारिकविषयाणां चिन्तनं करोति तस्य पुरुषस्य तेषु विषयेषु संगः अर्थात् अनुरागः उत्पन्नः भवति। संगात् कामः अर्थात् इच्छा उत्पन्ना भवति। यदि तस्याः इच्छायाः पूर्तिः न भवति तदा क्रोधः उत्पन्नः भवति। इदानीं श्लोकस्य आङ्ग्लार्थं पश्यामः। While constantly thinking over the objects of senses, a person develops attachment for them, and from that attachment, lust develops, and from lust, anger arises. इदानीम् अस्य श्लोकस्य शब्दार्थान् पश्यामः। विषयान् इत्यत्र विषय इति अकारान्तपुंलिङ्गशब्दः द्वितीया विभक्तिः बहुवचनम् अस्ति, अर्थात् सांसारिकपदार्थान्। ध्यायतः इत्यत्र ध्यै धातुः शत्रुप्रत्ययः पुंलिङ्गे षष्ठी विभक्तिः एकवचनं च अस्ति, अर्थात् यः सर्वदा ध्यानं करोति तस्य। पुंसः इत्यत्र पुंस इति सकारान्तपुंलिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् मानवस्य। तेषु इत्यत्र तद् इति दकारान्त सर्वनामशब्दः पुंलिङ्गे सप्तमी विभक्तिः बहुवचनम् अस्ति, अर्थात् सांसारिकविषयेषु। संगः इत्यत्र संग इति अकारान्तपुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् आसक्तिः अथवा अनुरागः। उपजायते इत्यत्र उपसर्गः जन् धातुः आत्मनेपदं लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् उत्पद्यते अथवा उत्पन्नः भवति। संगात् इत्यत्र संग इति अकारान्तपुंलिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति, अर्थात् अनुरागात्। कामः इत्यत्र काम इति अकारान्तपुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् कामना अथवा इच्छा। कामात् इत्यत्र काम इति अकारान्तपुंलिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति, अर्थात् इच्छातः। क्रोधः इत्यत्र क्रोध इति अकारान्तपुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् कोपः अथवा अप्रसन्नता। अभिजायते इत्यत्र अभि उपसर्गः जन् धातुः आत्मनेपदं लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् उत्पद्यते। अधुना भावावबोधनं कुर्मः। उपजायते अर्थात् उत्पन्नः भवति। कः उत्पन्नः भवति? संगः अर्थात् अनुरागः उत्पन्नः भवति। कस्य अनुरागः उत्पन्नः भवति? मानवस्य अनुरागः उत्पन्नः भवति। कीदृशस्य मानवस्य अनुरागः उत्पन्नः भवति? ध्यायतः अर्थात् ध्यानं कुर्वतः मानवस्य अनुरागः उत्पन्नः भवति। कान् ध्यायतः मानवस्य अनुरागः उत्पन्नः भवति? विषयान् ध्यायतः मानवस्य
अनुरागः उत्पन्नः भवति। विषयान् ध्यायतः मानवस्य कुत्र अनुरागः उत्पन्नः भवति? विषयान् ध्यायतः मानवस्य विषयेषु अर्थात् संसारे अनुरागः उत्पन्नः भवति। पुनः अनुरागात् कस्य उत्पत्तिः भवति? अनुरागात् कामस्य अर्थात् इच्छायाः उत्पत्तिः भवति। कामाच्च कः उत्पन्नः भवति? कामाच्च क्रोधः उत्पन्नः भवति। मित्राणि, एतावता अस्माभिः पञ्चमपाठस्य प्रथमः भागः पठितः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।